नमस्ते सदा वत्सले मातृभूमे त्वया हिन्दुभूमे सुखं वर्धितोऽहं महामङ्गले पुण्यभूमे त्वदर्थे पतत्वेशकायो नमस्ते नमस्ते प्रभो शक्तिमन् हिन्दुराष्ट्राङ्गभूता इमे सादरं त्वां नमामो वयं त्वदीयाय कार्याय बद्धाकदीयं शुभमाशिषं देहि तत्पूर्तये अजय्यां च विश्वस्य देहि शक्तिं सुशीलं जगद्ध्येनं भवे श्रुतं चैव यत्प्यन्तकाकीर्णमार्गम् स्वयं स्वीकृतं नः सुखं कार्ये समुत्कर्षणं श्रेयसस्येकमुख्यं परं साधनं नाम वीरव्रतं तदन्तः स्फुरद्वक्षया ध्येयनिष्ठा रदन्तः प्रजागर्तु तीव्रानिशम् विजेत्री च नः सम्पता कार्यशक्तिः विधायास्य धर्मस्य संरक्षणं परं वैभवं नेतुमेता स्वराष्ट्रं समर्था भवत्वा शिषा ते वृषम्